नमस्कार भक्तजन, देवाधिदेव महादेव म्हणजेच भगवान शिव यांच्या कृपादृष्टीने भक्तांचे सर्व दुःख आणि संकट क्षणभरात दूर होतात। त्यांच्या दया आणि करुणेमुळेच त्यांना भोलेनाथ म्हणतात। ते फक्त बेलपत्र अर्पण केल्यानेच प्रसन्न होतात। जर तुम्हाला शिवजींची अधिक कृपा मिळवायची असेल तर आज आम्ही तुम्हाला सांगणार असलेल्या मंत्राचा 108 वेळा जप करा। यामुळे तुमच्या संततीवर आणि कुटुंबावर कधीही कोणत्याही प्रकारचे संकट येणार नाही। या मंत्राच्या प्रभावामुळे तुम्हाला मनासारखे फळ आणि वरदान मिळेल। आईवडील आणि मुलांचे आरोग्य नेहमी चांगले राहील। घरातील सर्व क्लेश कायमचे मिटतील। व्यवसायात आणि छोट्या मोठ्या सर्व कामांमध्ये प्रगती होईल। शिवजी फक्त प्रसन्न होत नाहीत तर भक्तांच्या सर्व इच्छा पूर्ण करतात। या मंत्राचा 108 वेळा जप फक्त आज करायचा आहे। जसेच तुम्ही या मंत्राचा 108 वेळा जप कराल, भगवान शिव आपल्यावर कृपादृष्टी करणार आहेत। तुमची सर्व अडलेली कामे होणार आहेत। धनसंपत्तीचा असा साठा होईल की संपूर्ण जीवनभर पुरेल। फक्त तुम्हाला या मंत्राचा 108 वेळा जप करायचा आहे। जर कोणत्याही कारणास्तव तुम्हाला हा जप करता आला नाही तर तुम्ही हा मंत्र घरात किंवा दुकानात मोबाईलवर लावून 108 वेळा पूर्ण करू शकता। मंत्र असा आहे: ओम त्र्यंबकं यजामहे सुगंधि पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतम्। ॐ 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 त्र्यंबकं यजामहे सुगंधि पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतम्। मृत्युर्मुक्षीमामृतम्। ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीमामृतम्। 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 ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतम्। ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनम् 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 उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतम्। ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतम्। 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 ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतम्। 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 ततो मोक्षेममृतम्। ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीममृतम्। ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीममृतम्। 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 ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतम्। ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतम्। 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 ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतम्।